पारक विरेश्वरायक भक्तावचल कलियुगे श्री स्वामी भरतावतार तारकभाई मा ब्रह्मानन्दम् परमसुखदं केवलज्ञानमूर्ति द्वन्द्वा ीतं गगनसदृशम् ते नित्यं विमलमचरम् सर्वदे साक्षि भूतम् पावाचितं त्रिगुणरहितं सद्गुरो तं नमामि गुरोर

दे प्रकृया तथा श्री सद्गुरु स्वामी समर्थ महाराज देवताभ्यो नमः धृता स्नानं समर्पयामि धृता स्नानान्तरै नसुतो जग स्नानं समर्पयामि सकल पूजाते सर्वोच्चराजै गंध पुष्पं समर्पयामि शेषोच्चरते

एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दंते प्रचोदयात् एकदंतं चतुर्दशं पाशमं कुशदारणं रणतं तद्रमहि से ब्रह्माय वे देवताम्यो नमः स्वामी समर्थ महाराज देवताम्यो नमः प्रार्थनापूर्वा नमस्कारं करोमि हरि ओं तत्स हरि ओं तत्स हरि तत्स श्री स्वामी समर्थ जय जय स्वामी समरत महाराज श्री स्वामी समरत जय जय स्वामी समरत श्री स्वामी समर्त जय जय स्वामी समरत